पूजा पाठ, धर्म कर्म, अध्यात्म, रामायण, गीता, भागवत स्तोत्रों के मूल पाठ को श्रवण करने के लिए जुड़े हमारे इस चैनल से। अथ त्रयोदशोऽध्यायः। श्रीमद्भागवत महापुराण के चतुर्थ स्कंद के त्रयोदशोध्याय के मूल पाठ को श्रवण करें। श्रुतौ उवाच निशम्य कौशारविलोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभावो भगवत्यधोक्षसे प्रष्टुं पुनस्त्वं विदुरः प्रचक्रमे। विदुरौवाच के ते प्रचेतसो नाम कस्यापत्यानि सुव्रत कस्यान्ववाये प्रख्याताः कुत्र वा सत्रिमासत्। मन्मे महाभागवतं नारदं देवदर्शनं येन प्रोक्तः क्रियायोगः परिचर्या विधिर्हरेः। स्वधर्मशीलैः पुरुषैर्भगवान् यज्ञपूरुषः इज्यमानो भक्तिमतां नारदेनेरितः किल। यास्तां देवर्षिणा तत्र वर्णिता भगवत्कथाः मह्यं शुश्रूवये ब्रह्मन् कात्स्नेनाष्टुमर्हसि। मैत्रेय उवाच ध्रुवस्य चोत्कलः पुत्रः पितरि प्रस्थिते वनं सार्वभौमश्रियं नैच्छद् अधिराजासनं पितुः। स जन्मनोपशान्तात्मा निःसङ्गसमदर्शनः ददर्श लोके विततमात्मानं लोकमात्मनि। आत्मानं ब्रह्मनिर्वाणं प्रत्यस्तमितविग्रहम् अवबोध रसैकात्मानमानन्दमनुसन्ततम् अव्यवच्छिन्न योगाग्निर्दग्धकर्ममलाशयः स्वरूपमरुन्धारुन्धानो नात्मनोऽन्यं तदैक्षत। जडान्धबधिरोन्मत्तमूकाकृतिरतन्मतिः लक्षितः पथि बालानां प्रशान्तार्चिरिवानलः। मत्वां तं जलमुन्मत्तं कुलवृद्धा समन्त्रिणः वत्सरं भूपतिं चक्रुर्वैयासं भ्रमैसुतं। स्ववीथिर्वत्सरश्रेष्ठां भार्यासूतखलात्मजान् पुष्पार्वतिग्मकेतुं च इकमूर्जवसुं जयम्। पुष्पारुणस्य प्रभा भार्या दोषा चाद्वै बभूवतुः। प्रातर्मध्यन्दिनं सायोमितिहासन प्रभासुता प्रदोषो निशिथो विष्टो इति दोषा सुताश्रयः। विष्टः सुतं पुष्करिण्यां सर्वतेजसमादधे सचक्षुः सुतमाकुत्या पत्न्यां मनुमवायपः। मनोरसूत महिषी विरजाण्डलासुतान् पुरुं कुत्सं त्रितं दुम्नं सत्यवन्तमृतं मृतम्। अग्निष्टोममतिरात्रं प्रद्युम्न शिविमुल्कुकम् उल्मुको जनयत्पुत्रान् पुष्करिण्या खलोत्तमान्। अंगं सुमनसं व्याख्याति क्रतुमङ्गिरसं गयम् सुनीतांगस्य या पत्नी सुसवेवेन मूल्गणम्। यद्बौहशील्यासुराजर्षिर्निर्विष्णो निर्गात् पुरात् यमंवसे सुकुपिता वाग्वज्रा मुनेः किल। गतास्तोस्तस्य भूयस्ते मन्मथुर्दक्षिणं करम् अयाजके तदा लोके दस्युभिः पीडितः प्रजा। जातो नारायणासेन पृथुराद्यः क्षितीश्वरः। विदुरौवाच तस्य शीलानिधे साधो ब्रह्मण्यस्य महात्मनः। राज्ञः कथमद्भुतदृष्ट्वा प्रजां यद्दुमनां ययौ
किं वाह्येवेन उद्दिश्य ब्रह्मदण्ड मयूयुजन् दण्डव्रत धरे राज्ञी मुनयो धर्म कोविदा नावधेयः प्रजापालः प्रजाभिरग्यवानपि यद सौलोकपालानां विभत्योर्जः स्वतेजसा एतदाख्याहि मे ब्रह्मन् सुनीतात्मजचेष्टितं श्रद्धानाय भक्ताय त्वं परावरवित्तमः मैत्रेय उवाच अंगोश्वमेध्यं राजर्षिराजहार महाक्रतुं न जग्मुर्देवतास्तस्मिन्नाहुत्या ब्रह्मवादिभिः तमोचुर्विस्मितास्तत्र यजमानमथद्विजः हवीसि हुतमानानि न ते गृह्णन्ति देवता राजन् हविष्य दुष्टानि श्रद्धया साधितानि ते छन्दास्यातयामानि योजितानि धृतव्रतैः न विदामेह देवानां हेलनं वयमणमपि यन्न ग्रहन्ति भागान् स्वान् ये देवा कर्मसाक्षिणः मैत्रेय उवाच अंगोद्विजवचः श्रुत्वा यजमानः सुदुर्मनाः तद्भृष्टं व्यसजद्वाचं सदस्यास्तदनुज्ञया नागच्छन्त्याहुता देवा न गृह्णन्ति ग्रहाणि सदसस्पतयो ब्रूत किमवद्यं मया कृतं सदस्पतयः ऊचुः नारदेवेह भगवतो नाद्यं त्वामन्मनास्थितम् आस्तेकं प्राग्मनेघं यदि हेदक् स्वमत्प्रजः तथा साधय भद्रं ते आत्मानं सुप्रजं नृपो इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुक् तथा स्वभागश्रेयधेयानि गृहीष्यन्ति दियौकसः यद्यज्ञपुरुषः साक्षात् पत्याय हरिव्रतः तास्तान् कामान् हरिर्दद्यान् यान् कामयते जनः आराधितो तथैवैषं यथा पुंसा फलोदयः इति व्यवसिता विप्रास्तस्य राज्ञः प्रजातये पुरोडासं निर्वपन् श्रीपिविष्टाय विष्णवे तस्मात् पुरुष उत्तमस्थौ हेममाल्याम्बरः धरः हेममाल्यमलाम्बरः हिरण्येन पात्रेण सिद्धमादाय पायसं स विप्रानुगतो राजा गृहीत्वाञ्जलिनौदकम् अवघ्राय मुदां युक्तः प्रादात्पत्यामुदारथौ स तत्पुंसवन् राज्ञी प्रास्य वै पत्युराधते गर्भकालोपावृत्ते कुमारं शुश्रवे प्रजा स बालमेव पुरुषो मातामहनुव्रतः अधर्मासोद्भवं मृत्युं तेनाभवद् धार्मिकः सरासनमुद्यम्य मृगुर्वचनगोचरः हन्तस्याधुर्मृगान् दीनान् वेणोत्सावित्यरौञ्जनः आकीर्णे कीर्तो बलान् वैश्यानतिदारुणः प्रसह्य निरनुक्रोशः पशुमारमराममारयत् तं विचक्षखलं पुत्रं शासनैर्विविधै नृपः यथा न शासितुं कल्पो भ्रशमासीत् दुर्मनाः प्रायेणाभ्यर्चितो देवो ये प्रजाग्रह मेधिनः कदपत्यभृतं दुःखं येन विन्दति दुर्भरं यतः पापीयसी कीर्तिर्धर्मश्च महानणां यतो विरोधः सर्वेषां यत आधिरनवन्तकः कस्त्वं प्रजापदेशं वै मोहबन्धनमात्मनः पंडितो बहुमन्येत यदर्था क्लेशदाग्रहा
कदपत्यम्बरां मन्ये सदपत्याक्षोचां पदात् निर्विदेत ग्रहन्मर्त्यो यत्क्लेशानिवहाग्रह एवं स निर्विष्णमना नृपो ग्रहात् निशीथ उत्थाय महोदयोदयात् अलभ्य निद्रोनुपलक्षितो नभि हित्वां वनोबेन शुभं प्रसुप्तां विज्ञाय निर्विद्य गतं पतिं प्रजा पुरोहिमाद्य सुहृदगणादयः विचुक्य रुक्म्यामतिशोककातरा यथा निगूढं पुरुषं कुयोगिनः अलक्ष्यमन्त्य पदवी प्रजापतेर्हतोद्यमा प्रत्युपतस्रक्त मे पुरीं ऋषीन् समेतानभिवद्य शास्त्रवो न्यवेदयन् पौरवभर्त विप्लवं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे त्रयोदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल की जय।